ॐ अर्चितानां मूर्तीणां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचियोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां मुनिन्द्राणां सूर्यचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितृनः नक्षत्राणां ग्रहाणां च वायव्यग्नोर्नवस्तथा द्यावा प्रतिभ्योश्च तथा नमस्यामि कृताञ्जलि देवश्रीणां जनेन्द्रस्य सर्वलोकनमस्कृताम् अक्षय सदा दातृन्नमस्यं कृताञ्जलि प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे वश्यो सदा नमस्यामि कृताञ्जलि नमो गणेभ्यो सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिन्धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपान् तथैवान्यन्नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यदेदस्येषतः ये तु तेजसी ये चेते सोम सूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यो पितृभ्यो यतमानुषः नमो नमो नमस्ते मे प्रसीदन्तु सुधावुजः ओं देवताभ्यो पितृवश्यो महायोगिभ्यो एव च नमः स्वाहाय सुधाय नित्यमेव नमो नमः।